कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलदुरिहरितरं तं रामदूतं नमामि। कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलदुरिहरितरं तं रामदूतं नमामि। कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलदुरिहरितरं तं रामदूतं नमामि। कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलदुरिहरितरं तं रामदूतं नमामि। कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलदुरिहरितरं तं रामदूतं नमामि। कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलदुरिहरितरं तं रामदूतं नमामि। कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलदुरिहरितरं तं रामदूतं नमामि। कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलदुरिहरितरं तं रामदूतं नमामि। कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलदुरिहरितरं तं रामदूतं नमामि। कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलदुरिहरितरं तं रामदूतं नमामि।
कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलधुरिहरितरं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलधुरिहरितरं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलधुरिहरितरं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलधुरिहरितरं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलधुरिहरितरं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलधुरिहरितरं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलधुरिहरितरं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलधुरिहरितरं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलधुरिहरितरं तं रामदूतं नमामि कपिमुखमपि पूर्वं दक्षिणे नारसिंहं गरुडमुखमपि पश्चादुत्तरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलधुरिहरितरं तं रामदूतं नमामि
कपिमुखमपि पूर्वं दक्षिणेनारसिंहं गरुडमुखमपि पश्चादुतरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलधुरिहरितरं तं रामदूतं नमामि। कपिमुखमपि पूर्वं दक्षिणेनारसिंहं गरुडमुखमपि पश्चादुतरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलधुरिहरितरं तं रामदूतं नमामि। कपिमुखमपि पूर्वं दक्षिणेनारसिंहं गरुडमुखमपि पश्चादुतरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलधुरिहरितरं तं रामदूतं नमामि। कपिमुखमपि पूर्वं दक्षिणेनारसिंहं गरुडमुखमपि पश्चादुतरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलधुरिहरितरं तं रामदूतं नमामि। कपिमुखमपि पूर्वं दक्षिणेनारसिंहं गरुडमुखमपि पश्चादुतरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलधुरिहरितरं तं रामदूतं नमामि। कपिमुखमपि पूर्वं दक्षिणेनारसिंहं गरुडमुखमपि पश्चादुतरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलधुरिहरितरं तं रामदूतं नमामि। कपिमुखमपि पूर्वं दक्षिणेनारसिंहं गरुडमुखमपि पश्चादुतरे सुखस्रास्यं हयवदनं तोत्वं चिन्तयत वायुसोनं सकलधुरिहरितरं तं रामदूतं